ओम श्री महागणाधिपतये नमः। श्री महासरस्वत्यै नमः। श्री गुरुभ्यो नमः। हरि ओम। अथ श्रीकृष्णताण्डवस्तोत्रम्। ओम भजे व्रजैकनन्दनं समस्तपापखण्डनं स्वभक्तचित्तरञ्जनं सदैव नन्दनन्दनं सुपिच्छगुच्छमस्तकं सुनादवेणुहस्तकम् अनङ्गरङ्गशारगं नमामि सागरं भजे मनोजगर्वमोचनं विशालफाललोचनं विघातगोपशोभनं नमामि पद्मलोचनं करारविन्दभूधरं स्मितावलोकसुन्दरं महेन्द्रमानदारणं नमामि कृष्णवारणम् कदम्बसूनकुण्डलं सुचारुगण्डमण्डलं व्रजाङ्गनैकवल्लभं नमामि कृष्णदुर्लभम् यशोदयोसमोदया सकोपयादयानिधिं ह्युलूखले सुदस्सहं नमामि नन्दनन्दनम् नवीनगोपसागरं नवीनकेलिमन्दिरम् नवीनमेघसुन्दरं भजे व्रजैकमन्दिरम् सदैव पादपङ्कजं मदीयमानसे निजं ददाति नन्दबालकः समस्तभक्तपालकः समस्तगोपसागरीहृदं व्रजैकमोहनम् नमामि कुञ्जमध्यगं प्रसूनबालशोभनम् दृगन्तकान्तलिङ्गनं सहासबालसङ्गिनं दिने दिने नवं नवं नमामि नन्दसम्भवम् गुणाकरं सुखाकरं कृपाकरं कृपावनं सदा सुखैकदायकं नमामि गोपनायकम् समस्तदोषशोषणं समस्तलोकतोषणं समस्तदासमानसं नमामि कृष्णबालकम् समस्तगोपनागरीनिकामकामदायकम् दृगन्तचारुसायकं नमामि वेणुनायकम् भवो भवावतारकं भवाब्धिकर्णधारकम् यशोमते किशोरकं नमामि दुग्धचोरकम् विमुग्धमुग्धगोपिका मनोजदायकं हरिं नमामि जम्बुकानने प्रवृद्धवह्निपायनम् यथा तथा तथैव कृष्ण सर्वदा मया सदैव गीयतां तथा कृपा विधीयताम्। इति श्रीकृष्णताण्डवस्तोत्रं सम्पूर्णं। सर्वे जनाः सुखिनो भवन्तु, लोकाः समस्ताः सुखिनो भवन्तु। ओम नमः शिवाय।